ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थल नित्यवासरसिकां तत्क्षान्ति संवर्धिनी। पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल मंगा, पद्मनाभ प्रिया अलमेल मंगा, पद्मोद्भवा। హరి హరి హరి. सहकुटुम्बानां भक्तजनानां सर्वेषां सहकुटुम्बानां क्षेमस्थैर्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं लोकक्षेमार्थं राजराष्ट्राभिवृद्ध्यर्थं श्री पद्मावती महालक्ष्म्याः दिव्यचरणारविन्दयोः सहस्रनामार्चन कुङ्कुमार्चन पूजां च करिष्ये। कान्तस्थे पुरुषोत्तमः फणिपतिः शय्यासनं वाहनं वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितः त्वद्दासदासीगणः श्रीरित्येव च नाम ते भगवती ब्रूमः कथं त्वां वयम्। ॐ श्रीमते श्रीकेशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ हृषीकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ श्रीं श्रियै नमः। ॐ श्रीं श्रियै नमः। ॐ नित्यागतायै नमः। ॐ नित्यागतायै नमः। ॐ अनन्तनित्यायै नमः। ॐ अनन्तनित्यायै नमः। ॐ नन्दिन्यै नमः। ॐ नन्दिन्यै नमः। ॐ जनरञ्जन्यै नमः। ॐ जनरञ्जन्यै नमः। ॐ नित्यप्रकाशिन्यै नमः। ॐ नित्यप्रकाशिन्यै नमः। ॐ स्वप्रकाशस्वरूपिण्यै नमः। ॐ स्वप्रकाशस्वरूपिण्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ महाकाल्यै नमः। ॐ महाकाल्यै नमः। ॐ महाकन्यायै नमः। ॐ महाकन्यायै नमः। ॐ सरस्वत्यै नमः। ॐ सरस्वत्यै नमः। ॐ भोगवैभवसन्धात्र्यै नमः। ॐ भोगवैभवसन्धात्र्यै नमः। ॐ भक्तानुग्रहकारिण्यै नमः। ॐ भक्तानुग्रहकारिण्यै नमः। ॐ ईशावास्यायै नमः। ॐ ईशावास्यायै नमः। ॐ महामायायै नमः। ॐ महामायायै नमः। ॐ महादेव्यै नमः। ॐ महादेव्यै नमः। ॐ महेश्वर्यै नमः। ॐ महेश्वर्यै नमः। ॐ हृल्लेखायै नमः। ॐ हृल्लेखायै नमः। ॐ परमायै नमः। ॐ परमायै नमः। ॐ शक्तये नमः। ॐ शक्तये नमः। ॐ मातृकाबीजरूपिण्यै नमः। मातृकाबीजरूपिण्यै नमः। ॐ नित्यानन्दायै नमः। ॐ नित्यानन्दायै नमः। ॐ नित्यबोधायै नमः। ॐ नित्यबोधायै नमः। ॐ नादिन्यै नमः। ॐ नादिन्यै नमः। ॐ जनमोदिन्यै नमः। ॐ जनमोदिन्यै नमः। ॐ सत्यप्रत्ययिन्यै नमः। ॐ सत्यप्रत्ययिन्यै नमः। ॐ स्वप्रकाशात्मरूपिण्यै नमः। सत्यप्रकाशस्वरूपिण्यै नमः। ॐ त्रिपुरायै नमः। ॐ त्रिपुरायै नमः। ॐ भैरव्यै नमः। ॐ भैरव्यै नमः। ॐ विद्यायै नमः। ॐ विद्यायै नमः। ॐ हंसायै नमः। ॐ हंसायै नमः। ॐ वागीश्वर्यै नमः। ॐ वागीश्वर्यै नमः। ॐ शिवायै नमः। ॐ शिवायै नमः। ॐ वाग्देव्यै नमः। ॐ वाग्देव्यै नमः। ॐ महारात्र्यै नमः। ॐ महारात्र्यै नमः। ॐ कालरात्र्यै नमः। ॐ कालरात्र्यै नमः। ॐ त्रिलोचनायै नमः। ॐ त्रिलोचनायै नमः। ॐ भद्रकाल्यै नमः। ॐ भद्रकाल्यै नमः। ॐ कराल्यै नमः। ॐ कराल्यै नमः। ॐ महाकाल्यै नमः। ॐ महाकाल्यै नमः। ॐ तिलोत्तमायै नमः। ॐ तिलोत्तमायै नमः। ॐ काल्यै नमः। ॐ काल्यै नमः। ॐ करालवक्त्रान्तायै नमः। ॐ करालवक्त्रान्तायै नमः। ॐ कामाक्ष्यै नमः। ॐ कामाक्ष्यै नमः। ॐ कामदायै नमः। ॐ कामदायै नमः। ॐ शुभायै नमः। ॐ शुभायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डरूपेशायै नमः। ॐ चण्डरूपेशायै नमः। ॐ चामुण्डायै नमः। ॐ चामुण्डायै नमः। ॐ चक्रधारिण्यै नमः। ॐ चक्रधारिण्यै नमः। ॐ त्रैलोक्यजनन्यै नमः। ॐ त्रैलोक्यजनन्यै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ त्रैलोक्यविजयोत्तमायै नमः। ॐ त्रैलोक्यविजयोत्तमायै नमः। ॐ सिद्धलक्ष्म्यै नमः। ॐ सिद्धलक्ष्म्यै नमः। ॐ मोक्षलक्ष्म्यै नमः। ॐ मोक्षलक्ष्म्यै नमः। ॐ प्रसादिन्यै नमः। ॐ प्रसादिन्यै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ भगवत्यै नमः। ॐ भगवत्यै नमः। ॐ दुर्गायै नमः। ॐ दुर्गायै नमः। ॐ ऐन्द्रियै नमः। ॐ ऐन्द्रियै नमः। ॐ दाक्षायण्यै नमः। ॐ दाक्षायण्यै नमः। ॐ शिवायै नमः। ॐ शिवायै नमः। ॐ प्रत्यङ्गिरायै नमः। ॐ प्रत्यङ्गिरायै नमः। ॐ धरायै नमः। ॐ धरायै नमः। ॐ वेलायै नमः। ॐ वेलायै नमः। ॐ लोकमात्रे नमः। ॐ लोकमात्रे नमः। ॐ हरिप्रियायै नमः। ॐ हरिप्रियायै नमः। ॐ पार्वत्यै नमः। ॐ पार्वत्यै नमः। ॐ परमायै नमः। ॐ परमायै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ ब्रह्मविद्याप्रदायिन्यै नमः। ॐ ब्रह्मविद्याप्रदायिन्यै नमः। ॐ अरूपायै नमः। ॐ अरूपायै नमः। ॐ बहुरूपायै नमः। ॐ बहुरूपायै नमः। ॐ विरूपायै नमः। ॐ विरूपायै नमः। ॐ विश्वरूपिण्यै नमः। ॐ विश्वरूपिण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ वाण्यै नमः। ॐ वाण्यै नमः। ॐ परायै नमः। ॐ परायै नमः। ॐ परमात्मिकायै नमः। ॐ परमात्मिकायै नमः। ॐ कालिकायै नमः। ॐ कालिकायै नमः। ॐ पञ्चिकायै नमः। ॐ पञ्चिकायै नमः। ॐ वाग्मिन्यै नमः। ॐ वाग्मिन्यै नमः। ॐ हविषे नमः। ॐ हविषे नमः। ॐ प्रत्यधिदेवतायै नमः। ॐ प्रत्यधिदेवतायै नमः। ॐ देवमात्रे नमः। ॐ देवमात्रे नमः। ॐ सुरेशानायै नमः। ॐ सुरेशानायै नमः। ॐ वेदगर्भायै नमः। ॐ वेदगर्भायै नमः। ॐ अम्बिकायै नमः। ॐ अम्बिकायै नमः। ॐ धृत्यै नमः। ॐ धृत्यै नमः। ॐ सङ्ख्यायै नमः। ॐ सख्यायै नमः। ॐ जातये नमः। ॐ जातये नमः। ॐ क्रियाशक्त्यै नमः। ॐ क्रियाशक्त्यै नमः। ॐ प्रकृत्यै नमः। ॐ प्रकृत्यै नमः। ॐ मोहिन्यै नमः। ॐ मोहिन्यै नमः। ॐ मह्यै नमः। ॐ मह्यै नमः। ॐ यज्ञविद्यायै नमः। ॐ यज्ञविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ गुह्यविद्यायै नमः। ॐ गुह्यविद्यायै नमः। ॐ विभावर्यै नमः। ॐ विभावर्यै नमः। ॐ ज्योतिष्मत्यै नमः। ॐ ज्योतिष्मत्यै नमः। ॐ महामात्रे नमः। ॐ महामात्रे नमः। ॐ सर्वमन्त्रफलप्रदायै नमः। ॐ सर्वमन्त्रफलप्रदायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ हृदयग्रन्थिभेदिन्यै नमः। ॐ हृदयग्रन्थिभेदिन्यै नमः। ॐ सहस्रादित्यसङ्काशायै नमः। सहस्रादित्यसङ्काशायै नमः। ॐ चन्द्रिकायै नमः। ॐ चन्द्रिकायै नमः। चन्द्ररूपिण्यै नमः। ॐ चन्द्ररूपिण्यै नमः। ॐ गायत्र्यै नमः। ॐ गायत्र्यै नमः। ॐ सोमसम्भूत्यै नमः। ॐ सोमसम्भूत्यै नमः। ॐ सावित्र्यै नमः। ॐ सावित्र्यै नमः। ॐ प्रणवात्मिकायै नमः। ॐ प्रणवात्मिकायै नमः। ॐ शाङ्कर्यै नमः। ॐ शाङ्कर्यै नमः। ॐ वैष्णव्यै नमः। ॐ वैष्णव्यै नमः। ॐ ब्राह्म्यै नमः। ॐ ब्राह्म्यै नमः। ॐ सर्वदेव नमस्कृतायै नमः। ॐ सर्वदेव देवनमस्कृतायै नमः। ॐ दुर्गायै नमः। ॐ दुर्गायै नमः। ॐ सेव्यायै नमः। सेव्यायै नमः। ॐ कुबेराक्ष्यै नमः। ॐ कुबेराक्ष्यै नमः। ॐ करवीरनिवासिन्यै नमः। ॐ करवीरनिवासिन्यै नमः। ॐ जयायै नमः। ॐ जयायै नमः। ॐ विजयायै नमः। ॐ विजयायै नमः। ॐ जयन्त्यै नमः। ॐ जयन्त्यै नमः। ॐ अपराजितायै नमः। ॐ अपराजितायै नमः। ॐ कुब्जिकायै नमः। ॐ कुब्जिकायै नमः। ॐ कालिकायै नमः। ॐ कालिकायै नमः। ॐ शास्त्र्यै नमः। शास्त्र्यै नमः। ॐ वीणापुस्तकधारिण्यै नमः। वीणापुस्तकधारिण्यै नमः। ॐ सर्वज्ञशक्तये नमः। ॐ सर्वज्ञशक्तये नमः। ॐ श्रीशक्तये नमः। ॐ श्रीशक्तये नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ इडापिङ्गलिका मध्यमृणाली तन्तुरूपिण्यै नमः। ॐ इडापिङ्गलिका मध्यमृणाली तन्तुरूपिण्यै नमः। ॐ यज्ञेशान्यै नमः। ॐ यज्ञेशान्यै नमः। ॐ प्रथायै नमः। ॐ प्रथायै नमः। ॐ दीक्षायै नमः। ॐ ईक्षायै नमः। ॐ दक्षिणायै नमः। ॐ दक्षिणायै नमः। ॐ सर्वमोहिन्यै नमः। ॐ सर्वमोहिन्यै नमः। ॐ अष्टाङ्गयोगिन्यै नमः। ॐ अष्टाङ्गयोगिन्यै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ निर्बीजध्यानगोचरायै नमः। ॐ निर्बीजध्यानगोचरायै नमः। ॐ सर्वतीर्थस्थितायै नमः। ॐ सर्वतीर्थस्थितायै नमः। ॐ शुद्धायै नमः। ॐ शुद्धायै नमः। ॐ सर्वपर्वतवासिन्यै नमः। ॐ सर्वपर्वतवासिन्यै नमः। ॐ वेदशास्त्रप्रमायै नमः। ॐ वेदशास्त्रप्रमाणै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ षडङ्गादिपदक्रमायै नमः। ॐ षडङ्गादिपदक्रमायै नमः। ॐ शिवायै नमः। ॐ शिवायै नमः। ॐ धात्र्यै नमः। ॐ धात्र्यै नमः। ॐ शुभानन्दायै नमः। शुभानन्दायै नमः। ॐ यज्ञकर्मस्वरूपिण्यै नमः। ॐ यज्ञकर्मस्वरूपिण्यै नमः। ॐ व्रतिन्यै नमः। ॐ व्रतिन्यै नमः। ॐ मेनकायै नमः। ॐ मेनकायै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ ब्रह्माण्यै नमः। ॐ ब्रह्माण्यै नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ एकाक्षरपरायै नमः। ॐ एकाक्षरपरायै नमः। ॐ तारायै नमः। ॐ तारायै नमः। ॐ भवबन्धविनाशिन्यै नमः। भवबन्धविनाशिन्यै नमः। ॐ विश्वम्भरधरायै नमः। ॐ विश्वम्भरधरायै नमः। ॐ धारायै नमः। ॐ धारायै नमः। ॐ निराधारायै नमः। ॐ निराधारायै नमः। ॐ अधिकस्वरायै नमः। ॐ अधिकस्वरायै नमः। ॐ राकायै नमः। ॐ राकायै नमः। ॐ गुह्यै नमः। ॐ गुह्यै नमः। ॐ अमावास्यायै नमः। ॐ अमावास्यायै नमः। ॐ पूर्णिमायै नमः। ॐ पूर्णिमायै नमः। ॐ अनुमत्यै नमः। ॐ अनुमत्यै नमः। ॐ द्युतये नमः। ॐ द्युतये नमः। ॐ सिनीवाल्यै नमः। ॐ सिनीवाल्यै नमः। ॐ शिवायै नमः। ॐ शिवायै नमः। ॐ अवश्यायै नमः। ॐ अवश्यायै नमः। ॐ वैश्वदेव्यै नमः। ॐ वैश्वदेव्यै नमः। ॐ पिशङ्गिलायै नमः। ॐ पिशङ्गिलायै नमः। ॐ पिप्पलायै नमः। ॐ पिप्पलायै नमः। ॐ विशालाक्ष्यै नमः। ॐ विशालाक्ष्यै नमः। ॐ रक्षोघ्न्यै नमः। ॐ रक्षोघ्न्यै नमः। ॐ वृष्टिकारिण्यै नमः। ॐ वृष्टिकारिण्यै नमः। ॐ दुष्टविद्राविण्यै नमः। ॐ दुष्टविद्रारिण्यै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ सर्वोपद्रवनाशिन्यै नमः। ॐ सर्वोपद्रवनाशिन्यै नमः। ॐ शारदायै नमः। ॐ शारदायै नमः। ॐ शरसन्धानायै नमः। ॐ शरसन्धानायै नमः। ॐ सर्वशस्त्रस्वरूपिण्यै नमः। ॐ सर्वशस्त्रस्वरूपिण्यै नमः। ॐ युद्धमध्यस्थितायै नमः। ॐ युद्धमध्यस्थितायै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ सर्वभूतप्रभञ्जन्यै नमः। सर्वभूतप्रभञ्जन्यै नमः। ॐ अयुद्धायै नमः। ॐ अयुद्धायै नमः। ॐ युद्धरूपायै नमः। ॐ युद्धरूपायै नमः। ॐ शान्तायै नमः। ॐ शान्तायै नमः। ॐ शान्तस्वरूपिण्यै नमः। ॐ शान्तस्वरूपिण्यै नमः। ॐ गङ्गा सरस्वती वेणी यमुना नर्मदापदायै नमः। ॐ गङ्गा सरस्वती वेणी यमुना नर्मदापदायै नमः। ॐ समुद्रवसनावासायै नमः। ॐ समुद्रवसनावासायै नमः। ब्रह्माण्डश्रेणिमेखलायै नमः। ॐ ब्रह्माण्डश्रेणिमेखलायै नमः। ॐ पञ्चवक्त्रायै नमः। ॐ पञ्चवक्त्रायै नमः। ॐ दशभुजायै नमः। ॐ दशभुजायै नमः। ॐ शुद्धस्फटिकसन्निभायै नमः। ॐ शुद्धस्फटिकसन्निभायै नमः। ॐ रक्तायै नमः। ॐ रक्तायै नमः। ॐ कृष्णायै नमः। ॐ कृष्णायै नमः। ॐ सीतायै नमः। ॐ सीतायै नमः। ॐ पीतायै नमः। ॐ पीतायै नमः। ॐ सर्ववर्णायै नमः। ॐ सर्ववर्णायै नमः। ॐ निरीश्वर्यै नमः। ॐ निरीश्वर्यै नमः। ॐ कालिकायै नमः। ॐ कालिकायै नमः। ॐ चक्रिकायै नमः। ॐ चक्रिकायै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। सत्यायै नमः। ॐ सत्यायै नमः। ॐ वटुकास्थितायै नमः। ॐ वटुकास्थितायै नमः। ॐ तरुण्यै नमः। ॐ तरुण्यै नमः। ॐ वारुण्यै नमः। ॐ वारुण्यै नमः। ॐ नार्यै नमः। ॐ नार्यै नमः। ॐ ज्येष्ठादेव्यै नमः। ॐ ज्येष्ठादेव्यै नमः। ॐ सुरेश्वर्यै नमः। ॐ सुरेश्वर्यै नमः। ॐ विश्वम्भरधरायै नमः। ॐ विश्वम्भरधरायै नमः। ॐ कर्त्र्यै नमः। ॐ कर्त्र्यै नमः। ॐ गलार्गलविभञ्जन्यै नमः। ॐ गलार्गलविभञ्जन्यै नमः। ॐ सन्ध्यारात्रिदिवाज्योत्स्नायै नमः। सन्ध्यारात्रिदिवाज्योत्स्नायै नमः। ॐ कलाकाष्ठायै नमः। ॐ कलाकाष्ठायै नमः। ॐ निमेषिकायै नमः। ॐ निमेषिकायै नमः। ॐ उर्व्यै नमः। ॐ उर्व्यै नमः। ॐ कात्यायन्यै नमः। ॐ कात्यायन्यै नमः। ॐ शुभ्रायै नमः। ॐ शुभ्रायै नमः। संसारार्णवतारिण्यै नमः। संसारार्णवतारिण्यै नमः। ॐ कपिलायै नमः। ॐ कपिलायै नमः। ॐ कीलिकायै नमः। ॐ कीलिकायै नमः। ॐ अशोकायै नमः। ॐ अशोकायै नमः। ॐ मल्लिकायै नमः। ॐ मल्लिकायै नमः। ॐ नवमल्लिकायै नमः। ॐ नवमल्लिकायै नमः। ॐ देविकायै नमः। ॐ देविकायै नमः। ॐ नन्दिकायै नमः। ॐ शान्तायै नमः। शान्तायै नमः। ॐ भञ्जिकायै नमः। भञ्जिकायै नमः। ॐ भयभञ्जिकायै नमः। ॐ भयभञ्जिकायै नमः। ॐ कौशिक्यै नमः। ॐ कौशिक्यै नमः। ॐ वैदिक्यै नमः। ॐ वैदिक्यै नमः। ॐ देव्यै नमः। ॐ देव्यै नमः। ॐ सौर्यै नमः। ॐ सौर्यै नमः। ॐ रूपाधिकायै नमः। ॐ रूपाधिकायै नमः। ॐ अतिभासे नमः। ॐ अतिभासे नमः। ॐ दिग्वस्त्रायै नमः। दिग्वस्त्रायै नमः। ॐ नववस्त्रायै नमः। नववस्त्रायै नमः। ॐ कन्यकायै नमः। कन्यकायै नमः। ॐ कमलोद्भवायै नमः। कमलोद्भवायै नमः। ॐ श्रियै नमः। श्रियै नमः। ॐ सौम्यलक्षणायै नमः। सौम्यलक्षणायै नमः। ॐ अतीतदुर्गायै नमः। अतीतदुर्गायै नमः। ॐ सूत्रप्रबोधिकायै नमः। सूत्रप्रबोधिकायै नमः। ॐ श्रद्धायै नमः। श्रद्धायै नमः। ॐ मेधायै नमः। मेधायै नमः। ॐ कृतायै नमः। कृतायै नमः। ॐ प्रज्ञायै नमः। प्रज्ञायै नमः। ॐ धारणायै नमः। धारणायै नमः। ॐ कान्त्यै नमः। कान्त्यै नमः। ॐ श्रुतये नमः। श्रुतये नमः। ॐ स्मृतये नमः। स्मृतये नमः। ॐ धृतये नमः। धृतये नमः। ॐ धन्यायै नमः। धन्यायै नमः। ॐ भूतये नमः। भूतये नमः। ॐ इष्ट्यै नमः। ॐ मनीषिण्यै नमः। ॐ विरक्तये नमः। ॐ व्यापिन्यै नमः। ॐ मायायै नमः। ॐ सर्वमायाप्रभञ्जन्यै नमः। ॐ महेन्द्रे नमः। ॐ मन्त्रिण्यै नमः। ॐ सिंहे नमः। ॐ इन्द्रजालस्वरूपिण्यै नमः। ॐ अवस्थात्रयनिर्मुक्तायै नमः। ॐ गुणत्रयविवर्जितायै नमः। ॐ एषणात्रयनिर्मुक्तायै नमः। ॐ सर्वरोगविवर्जितायै नमः। ॐ योगिध्यानान्तगम्यायै नमः। ॐ योगध्यानपरायणायै नमः। ॐ त्रिशिखाविशेषज्ञायै नमः। ॐ वेदान्तज्ञानरूपिण्यै नमः। ॐ भारत्यै नमः। ॐ कमलायै नमः। ॐ भाषायै नमः। ॐ पद्मायै नमः। ॐ पद्मावत्यै नमः। ॐ कृतये नमः। ॐ गोमत्यै नमः। ॐ गोमत्यै नमः। ॐ गौर्यै नमः। ॐ ईशानायै नमः। ॐ हंसवाहिन्यै नमः। ॐ नारायण्यै नमः। ॐ प्रभाधारायै नमः। ॐ जाह्नव्यै नमः। ॐ शङ्करात्मजायै नमः। ॐ चित्रघण्टायै नमः। ॐ सुरन्दायै नमः। ॐ श्रियै नमः। ॐ मानव्यै नमः। ॐ मनुसम्भवायै नमः। ॐ स्तम्भिन्यै नमः। ॐ क्षोभिन्यै नमः। ॐ मार्यै नमः। ॐ ब्राह्मिण्यै नमः। ॐ शत्रुमारिण्यै नमः। ॐ मोहिन्यै नमः। ॐ द्वेषिण्यै नमः। ॐ वीरायै नमः। ॐ अघोरायै नमः। ॐ रुद्ररूपिण्यै नमः। ॐ रुद्रगामशिन्यै नमः। ॐ पुण्यायै नमः। ॐ कल्याण्यै नमः। ॐ लाभकारिण्यै नमः। ॐ देवदुर्गायै नमः। ॐ महादुर्गायै नमः। ॐ स्वप्नदुर्गायै नमः। ॐ अष्टभैरव्यै नमः। ॐ सूर्यचन्द्राग्निरूपायै नमः। ॐ ग्रहनक्षत्ररूपिण्यै नमः। ॐ बिन्दुनादकलातीतायै नमः। ॐ बिन्दुनादकलात्मिकायै नमः। ॐ दशवायुभुजाकारायै नमः। ॐ कलाषोडशसंयुतायै नमः। ॐ काश्यप्यै नमः। ॐ कमलायै नमः। ॐ देव्यै नमः। ॐ आदचक्रनिवासिन्यै नमः। ॐ मृणाधारायै नमः। स्थिरायै नमः। ॐ गुह्यायै नमः। ॐ देविकायै नमः। ॐ चक्ररूपिण्यै नमः। ॐ अविद्यायै नमः। शार्वर्यै नमः। ॐ भुञ्जायै नमः। ॐ जम्भासुरबर्हिण्यै नमः। ॐ श्रीकायै नमः। ॐ श्रीकलायै नमः। ॐ शुभायै नमः। कर्मनिर्मूलकारिण्यै नमः। ॐ आदिलक्ष्म्यै नमः। ॐ गुणाधारायै नमः। पञ्चब्रह्मात्मिकायै नमः। ॐ परायै नमः। ॐ श्रुतये नमः। ॐ ब्रह्ममुखावासायै नमः। ॐ सर्वसम्पत्तिरूपिण्यै नमः। ॐ मृतसञ्जीविन्यै नमः। ॐ मैत्र्यै नमः। ॐ कामवर्जितायै नमः। ॐ निर्माणमार्गदायै नमः। ॐ मय्यै नमः। ॐ बालिकायै नमः। ॐ क्षमायै नमः। ॐ सपर्यायै नमः। ॐ गुणिन्यै नमः। ॐ भिन्नायै नमः। ॐ निर्गुणायै नमः। ॐ अखण्डतायै नमः। ॐ शुभायै नमः। ॐ स्वामिन्यै नमः। ॐ वेदिन्यै नमः। ॐ शक्त्यायै नमः। ॐ शाम्बर्यै नमः। ॐ चक्रधारिण्यै नमः। ॐ दण्डिन्यै नमः। ॐ मुण्डिन्यै नमः। ॐ व्याघ्रे नमः। ॐ शिखिन्यै नमः। ॐ। सोमसंहितायै नमः। ॐ चिन्तामणये नमः। ॐ चिदानन्दायै नमः। ॐ पञ्चबाणप्रबोधिन्यै नमः। बाणश्रेणये नमः। ॐ सहस्राक्षे नमः। ॐ सहस्रभुजपादुकायै नमः। ॐ सन्ध्यावलये नमः। ॐ त्रिसन्ध्याख्यायै नमः। ॐ ब्रह्माण्डमणिभूषणायै नमः। ॐ वासव्ये नमः। ॐ वारुणीसेव्यायै नमः। ॐ कलियायै नमः। ॐ मन्त्ररञ्जन्यै नमः। ॐ जितप्राणस्वरूपिण्यै नमः। ॐ कान्तायै नमः। ॐ काम्यवरप्रदायै नमः। ॐ मन्त्रब्रह्मणविद्यार्थायै नमः। ॐ नादरूपायै नमः। ॐ हविष्मत्यै नमः। ॐ अधर्विण्यै नमः। ॐ श्रुत्यै नमः। ॐ शून्यायै नमः। ॐ कल्पनावर्जितायै नमः। ॐ सतये नमः। ॐ सत्ताजातायै नमः। ॐ प्रमायै नमः। ॐ अमेयायै नमः। ॐ प्रमित्यै नमः। ॐ प्राणदायै नमः। ॐ गतये नमः। ॐ अपर्णायै नमः। ॐ पञ्चवर्णायै नमः। ॐ सर्वदायै नमः। ॐ भुवनेश्वर्यै नमः। ॐ त्रैलोक्यमोहिन्यै नमः। ॐ विद्यायै नमः। ॐ सर्वभर्यै नमः। ॐ क्षरायै नमः। ॐ अक्षरायै नमः। ॐ हिरण्यवर्णायै नमः। ॐ हरिण्यै नमः। ॐ सर्वोपद्रवनाशिन्यै नमः। ॐ कैवल्यपदवीरेखायै नमः। ॐ सूर्यमण्डलसंस्थितायै नमः। ॐ सूर्यमण्डलमध्यस्थायै नमः। ॐ वह्निमण्डलस्थितायै नमः। ॐ वायुमण्डलमध्यस्थायै नमः। ॐ व्योममण्डलस्थितायै नमः। ॐ चक्रिकायै नमः। ॐ चक्रमध्यस्थायै नमः। ॐ चक्रमार्गप्रवर्तिन्यै नमः। ॐ किलागोग्रचक्रेशिन्यै नमः। ॐ पक्षपते नमः। ॐ पङ्क्तिपावनायै नमः। ॐ सर्वसिद्धान्तमार्गस्थायै नमः। ॐ षड्वर्णवर्जितायै नमः। ॐ शतरुद्रहरायै नमः। ॐ हन्त्यै नमः। ॐ सर्वसंहारकारिण्यै नमः। ॐ पुरुषायै नमः। ॐ पौरुष्यै नमः। ॐ तुष्टये नमः। ॐ सर्वतन्त्रप्रसूतिकायै नमः। ॐ अर्धनादीश्वर्यै नमः। ॐ देव्यै नमः। ॐ सर्वविद्याप्रदायिन्यै नमः। ॐ भार्गव्यै नमः। ॐ याजुषी विद्यायै नमः। ॐ सर्वोपनिषदास्थितायै नमः। ॐ व्योमकोशिकिलाप्राणायै नमः। ॐ पञ्चकोशविलक्षणायै नमः। ॐ पञ्चकोशात्मिकायै नमः। ॐ प्रतीचे नमः। ॐ पञ्चब्रह्मात्मिकायै नमः। ॐ शिवायै नमः। ॐ जगदारिण्यै नमः। ॐ पञ्चकर्मप्रसूतिकायै नमः। ॐ वाग्देव्याभरणाकारायै नमः। ॐ सर्वकाम्यस्थितायै नमः। ॐ अष्टादशषष्टिपीठिकायै नमः। ॐ विद्यायुतायै नमः। ॐ कालिकाकर्षणश्यामायै नमः। ॐ यक्षिण्यै नमः। ॐ किन्नरेश्वर्यै नमः। ॐ केतक्यै नमः। ॐ मल्लिकायै नमः। ॐ अशोकायै नमः। ॐ वाराह्यै नमः। ॐ धरण्यै नमः। ॐ ध्रुवायै नमः। ॐ नारसिंह्यै नमः। ॐ महोग्रास्यायै नमः। ॐ भक्तानामार्तिनाशिन्यै नमः। ॐ अन्तर्बलायै नमः। ॐ स्थिरायै नमः। ॐ लक्ष्म्यै नमः। जरामरणनाशिन्यै नमः। ॐ श्रीरञ्जितायै नमः। ॐ महाकालायै नमः। ॐ सोमसूर्याग्निलोचनायै नमः। ॐ आदित्यै नमः। ॐ देवसूत्रे नमः। अष्टपुत्रायै नमः। ॐ अष्टयोगिन्यै नमः। ॐ अष्टप्रकृतये नमः। अष्टाष्टविभ्राजिन्यै नमः। ॐ विकृताकृतये नमः। ॐ दुर्भिक्षध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ सीतायै नमः। ॐ सत्यायै नमः। ॐ रुक्मिण्यै नमः। ॐ ख्यातिजायै नमः। ॐ भार्गव्यै नमः। ॐ देव्यै नमः। ॐ देवयोनये नमः। ॐ तपस्विन्यै नमः। ॐ शाङ्कर्यै नमः। ॐ महाशोणायै नमः। ॐ गरुडोपस्थितसंस्थितायै नमः। ॐ सिंहिकायै नमः। ॐ व्याघ्रगायै नमः। ॐ देव्यै नमः। ॐ वायुगायै नमः। ॐ महाद्रिगायै नमः। ॐ अकारादिक्षकारान्त सर्वविद्यादिदेवतायै नमः। ॐ मन्त्रव्याख्यनिपुणायै नमः। ॐ ज्योतिषशास्त्रैकलोचनायै नमः। ॐ इडापिङ्गलिकामध्यसुषुम्नायै नमः। ॐ ग्रन्थिवेदिन्यै नमः। ॐ कालचक्राश्रयोपेतायै नमः। ॐ कालचक्रस्वरूपिण्यै नमः। ॐ वैशारद्यै नमः। ॐ मतिश्रेष्ठायै नमः। ॐ वरिष्ठायै नमः। ॐ सर्वदीपिकायै नमः। ॐ वैनायक्यै नमः। ॐ वरारोहायै नमः। ॐ श्रोणीवेलायै नमः। ॐ बहिर्वल्यै नमः। ॐ बिल्विण्यै नमः। ॐ जम्भिन्यै नमः। ॐ जृम्भकारिण्यै नमः। ॐ गणकारिण्यै नमः। ॐ शरण्यै नमः। ॐ चक्रिकायै नमः। ॐ अनन्तायै नमः। ॐ सर्वविद्यचिकित्सायै नमः। ॐ देवक्यै नमः। ॐ देवसङ्काशायै नमः। ॐ वारिधये नमः। ॐ करुणाकरायै नमः। ॐ शर्वर्यै नमः। ॐ सर्वसम्पन्नायै नमः। ॐ सर्वपापभ्रभञ्जन्यै नमः। ॐ एकमात्रायै नमः। ॐ द्विमात्रायै नमः। ॐ त्रिमात्रायै नमः। ॐ परायै नमः। ॐ अर्धमात्रपरायै नमः। ॐ सूक्ष्मायै नमः। ॐ सूक्ष्मार्धपरायै नमः। ॐ परायै नमः। ॐ एकवीरायै नमः। ॐ विशेषाख्यायै नमः। ॐ षष्ठीदेव्यै नमः। ॐ मनस्विन्यै नमः। ॐ नैष्कर्म्यायै नमः। ॐ निष्कलालोकायै नमः। ॐ ज्ञानकर्माधिकायै नमः। ॐ गुणायै नमः। ॐ स्तम्भायै नमः। सन्दोहायै नमः। ॐ व्योमाकारायै नमः। ॐ निरूपितायै नमः। ॐ गद्यपद्यात्मिकायै नमः। ॐ वाण्यै नमः। ॐ सर्वालङ्कारसंयुतायै नमः। ॐ साधुबन्धपदन्यासायै नमः। ॐ सर्वोकसे नमः। ॐ वराजै नमः। घटिकाबलायै नमः। षट्कर्मिण्यै नमः। ॐ षट्कर्मिण्यै नमः। कर्कशाकारायै नमः। कर्कशाकारायै नमः। सर्वकर्म विवर्जितायै नमः। ॐ सर्वकर्म विवर्जितायै नमः। आदित्यवर्णायै नमः। ॐ आदित्यवर्णायै नमः। अपराण्यै नमः। ॐ अपराण्यै नमः। कामिन्यै नमः। ॐ कामिन्यै नमः। वररूपिण्यै नमः। ॐ वररूपिण्यै नमः। ब्रह्माण्यै नमः। ब्रह्माण्यै नमः। ब्रह्मसन्तानायै नमः। ब्रह्मसन्तानायै नमः। वेदवागीश्वर्यै नमः। वेदवागीश्वर्यै नमः। शिवायै नमः। ॐ पुराणन्याय मीमांसा धर्मशास्त्रागमश्रुतायै नमः। पुराणन्याय मीमांसा धर्मशास्त्रागमश्रुतायै नमः। ॐ सद्यो वेदवत्यै नमः। सद्यो वेदवत्यै नमः। ॐ सर्वायै नमः। ॐ सर्वायै नमः। ॐ हंस्यै नमः। ॐ हंस्यै नमः। ॐ विद्याधिदेवतायै नमः। ॐ विद्याधिदेवतायै नमः। ॐ विश्वेश्वर्यै नमः। ॐ विश्वेश्वर्यै नमः। ॐ जगद्धात्र्यै नमः। जगद्धात्र्यै नमः। ॐ विश्वनिर्माणकारिण्यै नमः। ॐ विश्वनिर्माणकारिण्यै नमः। वैदिक्यै नमः। ॐ वैदिक्यै नमः। वेदरूपायै नमः। वेदरूपायै कालिकायै नमः। सर्वतत्त्वप्रवर्तिन्यै नमः। ॐ सर्वतत्त्वप्रवर्तिन्यै नमः। हिरण्यवर्णरूपायै नमः। हिरण्यवर्णरूपायै नमः। हिरण्यपदसम्भवायै नमः। हिरण्यपदसम्भवायै नमः। ॐ कैवल्यपदव्यै नमः। ॐ कैवल्यपदव्यै नमः। ॐ पुण्यायै नमः। ॐ पुण्यायै नमः। ॐ कैवल्यज्ञानलक्षितायै नमः। ॐ कैवल्यज्ञानलक्षितायै नमः। ब्रह्मसम्पत्तिरूपायै नमः। ब्रह्मसम्पत्तिरूपायै नमः। ब्रह्मसम्पत्तिकारिण्यै नमः। ब्रह्मसम्पत्तिकारिण्यै नमः। वारुण्यै नमः। ॐ वारुण्यै नमः। ॐ वरुणाराध्यायै नमः। ॐ वरुणाराध्यायै नमः। सर्वकर्मप्रवर्तिन्यै नमः। ॐ सर्वकर्मप्रवर्तिन्यै नमः। एकाक्षरपरायै नमः। ॐ एकाक्षरपरायै नमः। सर्वदारिद्र्यभञ्जिन्यै नमः। ॐ सर्वदारिद्र्यभञ्जिन्यै नमः। पाशाङ्कुशान्वितायै नमः। ॐ पाशाङ्कुशान्वितायै नमः। दिव्यायै नमः। ॐ दिव्यायै नमः। ॐ वीणाव्याख्यसूत्रभृते नमः। वीणाव्याख्यसूत्रभृते नमः। एकमूर्तये नमः। ॐ एकमूर्तये नमः। त्रयीमूर्तये नमः। ॐ त्रयीमूर्तये नमः। मधुकैटभभञ्जिन्यै नमः। मधुकैटभभञ्जिन्यै नमः। साङ्ख्यायै नमः। ॐ साङ्ख्यायै नमः। ॐ साङ्ख्यवत्यै नमः। ॐ साङ्ख्यवत्यै नमः। ॐ ज्वालायै नमः। ज्वालायै नमः। ज्वलन्त्यै नमः। ॐ ज्वलन्त्यै नमः। ॐ कामरूपिण्यै नमः। ॐ कामरूपिण्यै नमः। जाग्रत्यै नमः। जाग्रत्यै नमः। ॐ सर्वसम्पत्तये नमः। ॐ सर्वसम्पत्तये नमः। ॐ सुषुप्तायै नमः। ॐ सुषुप्तायै नमः। ॐ श्रेष्ठदायिन्यै नमः। ॐ श्रेष्ठदायिन्यै नमः। ॐ कपालिन्यै नमः। ॐ कपालिन्यै नमः। ॐ महादंष्ट्रायै नमः। ॐ महादंष्ट्रायै नमः। ॐ भ्रुकुटीकुटिलाननायै नमः। भ्रुकुटीकुटिलाननायै नमः। सर्वावासायै नमः। सर्वावासायै नमः। सुवासायै नमः। ॐ सुवासायै नमः। ॐ बृहत्यै नमः। ॐ बृहत्यै नमः। सृष्ट्यै नमः। सृष्ट्यै नमः। शर्वर्यै नमः। शर्वर्यै नमः। छन्दोगणप्रतिष्ठायै नमः। छन्दोगुणप्रतिष्ठायै नमः। कल्माश्यै नमः। कल्माश्यै नमः। करुणात्मिकायै नमः। करुणात्मिकायै नमः। चक्षुष्मत्यै नमः। चक्षुष्मत्यै नमः। महाघोषायै नमः। महाघोषायै नमः। गजर्मधरायै नमः। धर्मधरायै नमः। अश्विन्यै नमः। शनये नमः। ॐ शिल्पवैद्यत्रयो विद्यायै नमः। शिल्पवैद्यत्र विद्योदायै नमः। सर्वतो भद्रवासिन्यै नमः। सर्वभद्रवासिन्यै नमः। अचिन्त्यलक्षकारायै नमः। अचिन्त्यलक्षणकारायै नमः। सूत्रभाष्यनिबन्धनायै नमः। सूत्रभाष्यनिबन्धानायै नमः। सर्ववेदार्थसम्पतये नमः। सर्ववेदार्थसम्पदये नमः। सर्वशास्त्रमातृकायै नमः। सर्वशास्त्रार्थमातृकायै नमः। अकारादिक्षकारान्त सर्ववर्णकृतस्थलायै नमः। अकारादिक्षकारान्त सर्ववर्णकृतस्थलायै नमः। सर्वलक्ष्म्यै नमः। सर्वलक्ष्म्यै नमः। सदानन्दायै नमः। सदानन्दायै नमः। सारविद्यायै नमः। सारविद्यायै नमः। सदाशिवायै नमः। सदाशिवायै नमः। सर्वज्ञायै नमः। सर्वज्ञायै नमः। सर्वशक्त्या नमः। सर्वशक्त्यै नमः। केतकेरूपकायै नमः। केसरीरूपकायै नमः। नक्षत्रायै नमः। अक्षितायै नमः। अणिमादिगुणोपेतिकायै नमः। अणिमादिगुणोपेतायै नमः। पराकाष्ठायै नमः। पराकाष्ठायै नमः। परागतायै नमः। परागतये नमः। हंसयुक्तविमानस्थायै नमः। हंसयुक्तविमानस्थायै नमः। हंसारूढायै नमः। हंसारूढायै नमः। शशिप्रभायै नमः। शशिप्रभायै नमः। भवान्यै नमः। भवान्यै नमः। वासनाशक्तये नमः। वासनाशक्तये नमः। आकृतिस्थायै नमः। आकृतिस्थायै नमः। अखिलाखिलायै नमः। अखिलायै नमः। तन्त्रहेतवे नमः। तन्त्रहेतवे नमः। विचित्रन्यायै नमः। विचित्राङ्ग्यै नमः। व्योमगङ्गायै नमः। व्योमगङ्गायै नमः। वर्षायै नमः। वर्षायै नमः। ॐ वार्षिकायै नमः। वार्षिकायै नमः। सामरूपिण्यै नमः। सामरूपिण्यै नमः। महानद्यै नमः। महानद्यै नमः। नदीपुण्यायै नमः। नदीपुण्यायै नमः। अनन्यपुण्यगुणप्रियायै नमः। अनन्यपुण्यगुणप्रियायै नमः। समाधिगतबल्यार्थायै नमः। समाधिगतलभर्यार्थायै नमः। ॐ श्रोत्रव्यायै नमः। ॐ स्वप्रियायै नमः। गणायै नमः। नामाक्षरपदायै नमः। ॐ देव्यै नमः। उपसर्गनखाचिदायै नमः। ॐ निबोधोरुव्याद्यै नमः। ॐ जङ्घामातृकायै नमः। ॐ मन्त्ररूपिण्यै नमः। आसीनायै नमः। शयनायै नमः। तिष्ठन्त्यै नमः। रावणाधिकायै नमः। ॐ लक्षलक्षणयोगाध्यायै नमः। लक्षणयोगाध्यायै नमः। तादृज्ञानगुणाकृतये नमः। ॐ एकरूपायै नमः। ॐ अनेकरूपायै नमः। ॐ इन्दुरूपायै नमः। ॐ तदाकृतये नमः। ॐ समाधिस्थकारान्तायै नमः। ॐ विभक्तिवचनात्मिकायै नमः। ॐ स्वाहाकारायै नमः। ॐ स्वधाकारायै नमः। ॐ श्रीपत्यङ्गिरायै नमः। ॐ श्रीपत्यार्थाङ्गिन्यै नमः। ॐ नन्दिन्यै नमः। ॐ गम्भीरायै नमः। ॐ गहणायै नमः। गुह्यायै नमः। योनिलिङ्गास्तधारिण्यै नमः। ॐ शेषवासुकी संसेव्यायै नमः। ॐ चपलायै नमः। ॐ वरवर्णिन्यै नमः। ॐ करुण्यान्तरसम्पत्तये नमः। ॐ कीलकृते नमः। ॐ मन्त्रकीलिकायै नमः। शक्तिबीजात्मिकायै नमः। ॐ सर्वमन्त्रश्रेष्ठायै नमः। ॐ अक्षरकामायै नमः। ॐ आग्नेयिन्यै नमः। ॐ पार्थिवायै नमः। ॐ आप्यायै नमः। ॐ वायव्यायै नमः। ॐ व्योमकेतवे नमः। ॐ सत्यज्ञानात्मिकायै नमः। ॐ नन्दायै नमः। ब्राह्म्यै नमः। ॐ ब्रह्मण्यै नमः। ॐ सनातन्यै नमः। ॐ अविद्यावासनयायै नमः। ॐ मायायै नमः। ॐ प्रकृतये नमः। ॐ सर्वमोहिन्यै नमः। ॐ शक्तये नमः। ॐ धारणशक्तये नमः। ॐ विद्रूपायै नमः। ॐ चिञ्चक्ते नमः। ॐ योगिन्यै नमः। ॐ वक्त्रारुणायै नमः। ॐ महामायायै नमः। ॐ मरीचये नमः। ॐ मधुमर्दिन्यै नमः। ॐ विराट्रूपिण्यै नमः। ॐ स्वाहायै नमः। ॐ स्वधायै नमः। ॐ शुद्धायै नमः। ॐ निरोस्तये नमः। ॐ सुभक्तिगायै नमः। ॐ निरूपितत्यै नमः। ॐ विद्यायै नमः। ॐ नित्यानित्यस्वरूपिण्यै नमः। ॐ वैराग्यमार्गसञ्चरायै नमः। ॐ सर्वतत्त्वस्वरूपिण्यै ॐ सर्वसत्पददर्शिन्यै नमः। ॐ जालन्धर्यै नमः। ॐ मृडान्यै नमः। ॐ भवान्यै नमः। ॐ भवभञ्जन्यै नमः। ॐ त्रिकालज्ञायै नमः। त्रिकालज्ञानचित्तये नमः। ॐ त्रिकालज्ञानदायै नमः। त्रिकालज्ञानदायिन्यै नमः। नादातीतायै नमः। ॐ नादातीतायै नमः। ॐ स्मृतये नमः। ॐ स्मृतये नमः। ॐ प्रज्ञायै नमः। प्रज्ञायै नमः। धात्रीरूपायै नमः। धात्रीरूपायै नमः। ॐ त्रिपुष्करायै नमः। त्रिपुष्करायै नमः। ॐ पराजितायै नमः। विधानज्ञायै नमः। ॐ विधानज्ञायै नमः। विधानज्ञायै नमः। ॐ विशेषज्ञानात्मिकायै नमः। विशेषितगुणात्मिकायै नमः। ॐ हिरण्यकेशिन्यै नमः। ॐ हेमायै नमः। ॐ हेमायै नमः। ॐ ब्रह्मसूत्रविलक्षणायै नमः। ब्रह्मसूत्रविचक्षणायै नमः। असंख्येय पदार्थ सर्ववर्णवर्जन्यै नमः। असंख्येय पदार्थान्त सर्ववर्ण व्यञ्जन वैरव्यै नमः। ॐ मधुजिह्वायै नमः। ॐ मधुमत्यै नमः। ॐ मधुसोदरायै नमः। मधुमासोदयायै नमः। ॐ माधवे नमः। ॐ माधव्यै नमः। ॐ महाभागायै नमः। मेघगम्भीरनिर्वस्वायै नमः। गम्भीरनिस्वरायै नमः। ॐ ब्रह्मविष्णुमहेश्वरज्ञातव्यार्थविशेषगायै नमः। ब्रह्मविष्णुमहेशादिज्ञातव्यार्थविशेषगायै नमः। ॐ नाभो वह्निशिखाकारायै नमः। वह्निशिखाकारायै नमः। ललाटे चन्द्रसन्निभायै नमः। ललाटे चन्द्रसन्निभायै नमः। ॐ भूमध्ये भास्करायै नमः। भूमध्ये भास्करायै नमः। ॐ हृदि सर्वकराकृतये नमः। हृदि सर्वात्तरायै नमः। ॐ कृतिर्भान्तिभरण्यन्त कृत्तिकादिभरण्यन्त नक्षत्र नक्षत्रोतिकायै नमः। ॐ ग्रह्यविद्यात्मिकायै नमः। ग्रहविद्यात्मिकायै नमः। ॐ ज्योतिषे नमः। ज्योतिषे नमः। ॐ ज्योतिष्वदे नमः। ज्योतिर्विदे नमः। ॐ मतिजीविकायै नमः। जीविकायै नमः। ॐ ब्रह्माण्डगर्भिण्यै नमः। ब्रह्माण्डगर्भिण्यै नमः। ॐ बालायै नमः। बालायै नमः। सप्तावरणदेवतायै नमः। सप्तावरणदेवतायै नमः। वैराज्योत्तमसाम्राज्यायै नमः। वैराजोत्तमसाम्राज्यायै नमः। कुमारकुशलोचनदायै नमः। कुमारकुशलोदयायै नमः। ॐ बगलायै नमः। बगलायै नमः। ॐ भ्रमराम्बायै नमः। भ्रमराम्बायै नमः। ॐ शिवदूत्यै नमः। शिवदूत्यै नमः। ॐ शिवात्मिकायै नमः। शिवात्मिकायै नमः। ॐ मेरुविद्यादिसंस्थानायै नमः। मेरुविद्यादिसंस्थानायै नमः। ॐ काशीपुराविरासिन्यै नमः। काशीपुरवासिन्यै नमः। ॐ योगिन्यै नमः। योगनिद्रायै नमः। ॐ महानिद्रायै नमः। ॐ विनिद्रायै नमः। ॐ राक्षसाश्रितायै नमः। ॐ सुवर्णदायै नमः। ॐ महागङ्गायै नमः। ॐ पञ्चाख्यायै नमः। पञ्चसंहतये नमः। पञ्चसंहतये नमः। सुप्रजातायै नमः। सुवीर्यायै नमः। ॐ सुवीर्यायै नमः। ॐ सुवीरायै नमः। ॐ सुपोषायै नमः। ॐ सुपोषायै नमः। ॐ सुपतये नमः। ॐ सुपतये नमः। ॐ शिवायै नमः। ॐ शिवायै नमः। ॐ सुगृहायै नमः। ॐ सुगृहायै नमः। ॐ रक्तबीजान्तायै नमः। ॐ रक्तबीजान्तायै नमः। ॐ हतकन्दर्पजीविकायै नमः। ॐ हतकन्दर्पजीविकायै नमः। ॐ समुद्रव्योममध्यस्थायै नमः। समुद्रव्योममध्यस्थायै नमः। ॐ समबिन्दुसमाश्रयायै नमः। ॐ समबिन्दुसमाश्रयायै नमः। ॐ सौभाग्यरसजीवितायै नमः। ॐ सौभाग्यरसजीवनायै नमः। ॐ सारासारविवेकदृशे नमः। ॐ सारासारविवेकदृशे नमः। ॐ त्रिवल्यादिसुपुष्टाङ्गायै नमः। ॐ त्रिवल्यादिसुपुष्टाङ्गायै नमः। ॐ भारत्यै नमः। ॐ भारत्यै नमः। ॐ भरताश्रितायै नमः। भरताश्रितायै नमः। नादब्रह्ममय्यै नमः। ॐ नादब्रह्ममय्यै नमः। ॐ विद्यायै नमः। ॐ विद्यायै नमः। ॐ ज्ञानब्रह्ममयीपरायै नमः। ॐ ज्ञानब्रह्ममयी परायै नमः। ॐ ब्रह्मनाडीनिरुक्तायै नमः। ॐ ब्रह्मनाडी निरुक्तायै नमः। ॐ ब्रह्मकैवल्यसाधनायै नमः। ॐ ब्रह्मकैवल्यसाधनायै नमः। ॐ कालकेयमहोदारवीर्यविक्रमरूपिण्यै नमः। ॐ कालिकेयमहोदारवीर्यविक्रमरूपिण्यै नमः। ॐ बडवाग्निशिखावक्त्रायै नमः। ॐ बडवाग्निशिखावक्त्रायै ॐ नमः। महाकबलतर्पणायै नमः। महाकबलतर्पणायै ॐ नमः। महाभूतायै नमः। ॐ महाभूतायै नमः। ॐ महादर्पायै नमः। ॐ महादर्पायै नमः। ॐ महासारायै नमः। महासारायै नमः। ॐ महाक्रतवे नमः। ॐ महाक्रतवे नमः। ॐ पञ्चभूतायै नमः। ॐ पञ्चभूतायै नमः। ॐ महाग्रासायै नमः। ॐ महाग्रासायै नमः। ॐ पञ्चभूताधिदेवतायै नमः। ॐ पञ्चभूताधिदेवतायै ॐ नमः। सर्वप्रमाणायै नमः। ॐ सर्वप्रमाणायै नमः। ॐ सम्पत्तये नमः। ॐ सम्पत्तये नमः। ॐ सर्वरोगप्रतिक्रियायै नमः। ॐ सर्वरोगप्रतिक्रियायै नमः। ॐ ब्रह्माण्डान्तर्बहिर्व्याप्तायै नमः। ॐ ब्रह्माण्डान्तर्बहिर्व्याप्तायै नमः। ॐ विष्णुवक्षोभूषणायै नमः। विष्णुवक्षोविभूषणायै नमः। ॐ शाङ्कर्यै नमः। शाङ्कर्यै नमः। ॐ विधिवक्त्रास्थायै नमः। विधिवक्त्रस्थायै नमः। ॐ प्रवरायै नमः। प्रवरायै नमः। ॐ वरहेतुक्यै नमः। ॐ वरहेतुक्यै नमः। हेममालायै नमः। हेममालायै नमः। शिखामालायै नमः। शिखामालायै नमः। त्रिशिखायै नमः। त्रिशिखायै नमः। ॐ पञ्चलोचनायै नमः। पञ्चलोचनायै नमः। ॐ सर्वागमायै नमः। ॐ सर्वागमायै नमः। सदाचारायै नमः। ॐ सदाचारायै नमः। मर्यादायै नमः। मर्यादायै नमः। यातुभञ्जन्यै नमः। यातुभञ्जन्यै नमः। ॐ पुण्यश्लोकप्रबन्धाढ्यायै नमः। पुण्यश्लोकप्रबन्धाढ्यायै नमः। ॐ सर्वान्तर्व्यामिरूपिण्यै नमः। सर्वान्तर्व्यामिरूपिण्यै नमः। ॐ सामगानसमाराध्यायै नमः। ॐ सामगानसमाराध्यायै नमः। ॐ श्रोतिकर्णरसायनायै नमः। श्रोत्रकर्णरसायनायै नमः। ॐ जीवलोकैकजीवतायै नमः। जीवलोकैकजीवात्मये नमः। ॐ भद्रोदारविलोकनायै नमः। भद्रोदारविलोकनायै नमः। ॐ नमः। षड्कोटिलसत्कान्त्यै नमः। तरुण्यै नमः। ॐ तरुण्यै नमः। हरिसुन्दर्यै नमः। ॐ हरिसुन्दर्यै नमः। मीननेत्रायै नमः। ॐ मीननेत्रायै नमः। इन्द्राक्ष्यै नमः। ॐ इन्द्राक्ष्यै नमः। विशालाक्ष्यै नमः। ॐ विशालाक्ष्यै नमः। सुमङ्गलायै नमः। ॐ सुमङ्गलायै नमः। सर्वमङ्गलसम्पन्नायै नमः। सर्वमङ्गलसम्पन्नायै नमः। ॐ अत्युच्छितपदान्तस्थायै नमः। अत्युच्छितपदास्थितायै नमः। परमव्योमनायक्यै नमः। ॐ परमव्योमनायक्यै नमः। ॐ नागपृष्ठगताराध्यायै नमः। नागपृष्ठगताराध्यायै नमः। विष्णुलोकनिवासिन्यै नमः। ॐ विष्णुलोकविलासिन्यै नमः। वैकुण्ठराजमहिष्यै नमः। वैकुण्ठराजमहिष्यै नमः। श्रीरङ्गनगराश्रितायै नमः। श्रीरङ्गनगराश्रितायै नमः। ॐ श्रीरङ्गनायक्यै नमः। ॐ श्रीरङ्गनायक्यै नमः। ॐ भूपुत्र्यै नमः। ॐ भूपुत्र्यै नमः। ॐ कृष्णायै नमः। ॐ कृष्णायै नमः। वरदवल्लभायै नमः। ॐ वरदवल्लभायै नमः। कोटिब्रह्माण्डसंसेव्यायै नमः। ॐ कोटिब्रह्माण्डसंसेव्यायै नमः। कोटिरुद्रादिकीर्तितायै नमः। ॐ कोटिरुद्रादिकीर्तितायै नमः। मातुलुङ्ग शृङ्गमय खेटं बिभ्रत्यै नमः। ॐ सुवर्णशकटं बिभ्रत्यै नमः। ॐ पद्मन्दयं ददानायै नमः। पूर्णकुम्भं बिभ्रत्यै नमः। ॐ कीरं दधानायै नमः। ॐ वरदाभयदानायै नमः। ॐ पाशं बिभ्रत्यै नमः। ॐ अङ्कुशं बिभ्रत्यै नमः। ॐ शङ्खं वहन्त्यै नमः। ॐ चक्रं वहन्त्यै नमः। ॐ शूलं वहन्त्यै नमः। ॐ कृष्णाभिकां वहन्त्यै नमः। ॐ धनुर्बाणौ बिभ्रत्यै नमः। ॐ अक्षमालां दधानायै नमः। ॐ चिन्मुद्रा बिभ्रत्यै नमः। ॐ अष्टादशभुजायै नमः। ॐ लक्ष्मी नमः। ॐ महाष्टाक्षरपीठिकायै नमः। ॐ होमनीलादिसंसेव्यायै नमः। ॐ शान्तार्तञ्चिन्ये नमः। ॐ पद्मायै नमः। ॐ पद्मालयायै नमः। ॐ पद्म्यै नमः। ॐ पूर्णकुम्भाभिषेचितायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दिराभाक्ष्यै नमः। ॐ इन्दिराभाक्ष्यै नमः। क्षीरसागरकन्यकायै नमः। क्षीरसागरकन्यकायै नमः। भार्गव्यै नमः। भार्गव्यै नमः। स्वतन्त्रेच्छायै नमः। ॐ स्वतन्त्रेच्छायै नमः। वशीकृतजगत्पतये नमः। वशीकृतजगत्पतये नमः। मङ्गलानां मङ्गलायै नमः। मङ्गलानां मङ्गलायै नमः। देवतानां देवतायै नमः। देवतानां देवतायै नमः। उत्तमानामुत्तमायै नमः। उत्तमानामुत्तमायै नमः। श्रेयसे नमः। ॐ श्रेयसे नमः। परममातृकायै नमः। परमामृतायै नमः। धनधान्याभिवृद्धये नमः। धनधान्याभिवृद्धये नमः। सार्वभौमसुखोच्छ्रितायै नमः। सार्वभौमसुखोच्छ्रितायै नमः। आन्दोलिकादिसौभाग्यायै नमः। आन्दोलिकादिसौभाग्यायै नमः। ॐ मत्तेभादिमहोदयायै नमः। मत्तेभादिमहोदयायै नमः। पुत्रपौत्राभिवृद्धये नमः। विद्याभोगबलाधिकायै नमः। ॐ आयुरारोग्यसम्पत्तये नमः। ॐ अष्टैश्वर्यायै नमः। ॐ परमेश विभूतये नमः। ॐ सूक्ष्मात् सूक्ष्मातरागये नमः। ॐ सदयापाङ्गसन्धत्त ब्रह्माद्रादिपदस्थितायै नमः। ॐ सदयापाङ्गसन्धत्त ब्रह्मेन्द्रादिपदस्थितये नमः। सदयापाङ्गसन्धस्त ब्रह्मेन्द्रादिपदस्थितये नमः। ॐ अव्याहत महाभाग्यायै नमः। अव्याहत महाभाग्यायै नमः। अक्षोभ्य विक्रमायै नमः। अक्षोभ्य विक्रमायै नमः। वेदानां समन्वयायै नमः। वेदानां समन्वयायै नमः। ॐ वेदानाम् अविरोधायै नमः। वेदानाम् विरोधयायै नमः। ॐ निःश्रेयसपदप्राप्ति साधनायै नमः। निःश्रेयपदप्राप्ति साधनायै नमः। निःश्रेयसपदप्राप्ति फलायै नमः। निःश्रेयसपदप्राप्ति फलानायै नमः। ॐ श्रीमन्त्रराजराज्यै नमः। श्रीमन्त्रराजराज्यै नमः। ॐ श्रीविद्यायै नमः। श्रीविद्यायै नमः। ॐ क्षेमकारिण्यै नमः। क्षेमकारिण्यै नमः। ॐ श्रीं बीजजपसन्तुष्टायै नमः। श्रीं बीजजपसन्तुष्टायै नमः। ॐ ऐं ह्रीं श्रीं बीजपालिकायै नमः। ॐ ऐं ह्रीं श्रीं बीजपालिकायै नमः। ॐ प्रपत्तिमार्गसुलभायै नमः। ॐ प्रपत्तिमार्गसुलभायै नमः। ॐ विष्णुप्रथमकिङ्कर्यै नमः। विष्णुप्रथमकिङ्कर्यै नमः। ॐ क्लीङ्कारार्थसवित्र्यै नमः। ॐ सौमङ्गल्याधिदेवतायै नमः। सौमङ्गल्याधिदेवतायै नमः। श्रीषोडशाक्षरी विद्यायै नमः। श्रीषोडशाक्षरी विद्यायै नमः। ॐ श्रीयन्त्रपुरवासिन्यै नमः। श्रीयन्त्रपुरवासिन्यै नमः। ॐ सर्वमङ्गलमाङ्गल्यायै नमः। सर्वमङ्गलमाङ्गल्यायै नमः। ॐ शिवायै नमः। ॐ शिवायै नमः। ॐ सर्वार्थसाधिकायै नमः। सर्वार्थसाधिकायै नमः। ॐ शरण्यै नमः। ॐ शरण्यै नमः। ॐ त्र्यम्बकायै नमः। त्र्यम्बकायै। दुर्गायै नमः। ॐ देव्यै नमः। देव्यै नमः। ॐ नारायण्यै नमः। नारायण्यै नमः। ॐ श्रीं पद्मावती देव्यै नमः। ॐ श्रीं श्री पद्मावती देव्यै नमः। नानाविध परिमलानि कुङ्कुमानि समर्पयामि। सर्वं श्री श्रीनिवासार्पणमस्तु। తీసుకోవాలి. రెడీగా.